यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयमन्यः सुर सरस्वती भण्डागारस्य रक्षणे पोषणे च तत्पराः भारतस्य श्रुतकीर्तय विद्वांसः व्यासश्री परिवारस्य महामान्याः सदस्याः भगवद्विधानां विदुषां साक्षात् आशीर्वादेन भगवत्याः शारदायाश्च आशीर्वचसा करुणादृष्ट्या अयं व्यासश्री ज्ञानदीपकार्यक्रमः प्रचलितः भवति। मन्यः भवन्तः जानन्ति भारतस्य लब्ध प्रतिष्ठ विश्वविद्यालयेषु आचार्याः समागताः सन्तः संस्कृतस्य रक्षणार्थं संस्कृतस्य पोषणार्थं विशेषतया करुणातापकाले संस्कृत शास्त्राणाम् अवबोधनार्थं लोकहिताय छात्रहिताय समाज कल्याणाय च अत्र आगत्य शास्त्रामृतं प्रयच्छन्ति। तेन वयं तृप्ताः शास्त्रस्य अपि सुरक्षा भवति। अद्य समागतः आदौ अस्माभिः वैदिक शास्त्रम् आधारीकृत्य दर्शन शास्त्रम् आधारीकृत्य व्याकरण शास्त्रम् आधारीकृत्य प्रायशः 60 व्याख्यानानि समायुक्तानि। इदानीं काव्यशास्त्रमूलरीकृत्य एव पर्यालोचनं चलति। काव्यशास्त्रमूलरीकृत्य इदानीं यावत् 15 व्याख्यानानि प्रायशः जातानि। अस्माकं तु कल्पनया 20 व्याख्यानानि सन्ति। यतोहि संपूर्ण भारतवर्षे काव्यशास्त्रस्य अध्येतारः बहवः सन्ति, काव्यशास्त्रस्य जिज्ञासवः बहवः सन्ति। बहुषु स्थलेषु काव्यशास्त्रस्य जिज्ञासा शंका वर्तते। तासां शंकानां समाधानार्थम् अयं प्रयासः। अत्र छात्राः समागच्छन्ति वृत्तिलाभार्थं, छात्राः समागच्छन्ति शंका समाधानार्थं, छात्राः समागच्छन्ति संस्कृतस्य सुरक्षार्थं। तत्र क्रमे अद्य समयः समागतः यत् आचार्य मम्मटेन विशेषतया मम्मटाचार्याः भवन्ति ध्वनिमार्गस्य इदानीन्तरं यावत् प्रसिद्धाः प्रमुखाः प्रामाणिकाः विद्वांसः। तेषां काव्यतत्त्वानाम् आधारेण काव्यस्य ये भेदाः सन्ति तेषां भेदानां चर्चा भवति। प्रथमदिवसे ध्वनिकाव्यस्य चर्चा, तदनन्तरं गुणियुतव्यङ्ग्यस्य चर्चा, ध्वनिकाव्यस्य चर्चा निमित्तं कालिदास विश्वविद्यालय समागताः सन्ति आचार्याः नन्दापुरी महोदय। पुनश्च मध्यम काव्यस्य चर्चार्थं समागताः सन्ति लाल बहादुर शास्त्री केन्द्रीय विश्वविद्यालयस्य मान्यः अध्यापकाः मान्यः आचार्याः धर्मानंद राउत महोदयाः। अद्य चित्रकाव्यस्य यद् भेदद्वयं वर्तते, शब्दचित्रम् अर्थचित्रं, तत्र शब्दचित्रम् इत्यस्य यत् विमर्शः इत्यस्य यत् तत्त्वं तत्तत्त्वम् उपस्थापयितुम् अस्माभिः सह सन्ति प्रामाणिकाः विद्वांसः, काव्यशास्त्रे कृतभरी परिश्रमाः विद्वांसः, तलस्पर्शि विद्वांसः महामान्याः आचार्याः वसंत कुमार मिश्र महोदय। अद्य अत्र कार्यक्रमं संयोजनार्थं समागताः सन्ति तिरुपतीयाः सोमनाथ दास महोदयाः, मंगलाचरणार्थं समागताः सन्ति आचार्य दुर्गाशरणरथ महोदयाः। अलं बहुना येषाम् आशीर्वादेन सदा सर्वदा अस्माकं कार्यक्रमः चलति। तत्र तु इदानीम् अस्माकं यथा ध्वनितत्त्वे तत्त्वद्वयम् अवलोक्यते। वाच्यतत्त्वमानास्तु तस्य भेदं भवतु तथा अस्माकं तु काव्यशास्त्रस्य सारं प्रचालयितुम् अस्माभिः सह भामान्याः तलस्पर्शि विद्वांसः सर्वेषां गुरवः अत्र सन्ति। अस्मिन् सन्ति आचार्याः हरेकृष्ण सत्पथि महोदयः, येषां मुखारविन्दा सदा सर्वदा सरस्वती निस्सरति, कदाचित् सरस्वती नागते चेत् सा दुःखिता भवति। अपरे विद्वांसः भवन्ति अस्माकं महामान्याः आचार्याः श्रद्धेयाः योगाचार्याः काव्यरसैकधन्याः आचार्य प्रमोदचन्द्र मिश्र महोदयाः। ते अपि अत्र स्वागतं व्याहरिष्यन्ति। अस्तु, इदानीं वयं तावत् कार्यक्रमस्य प्रारम्भं करिष्यामः। अद्य नान्दीवाक्यार्थम् अहम् अनुरोधं करोमि। दुर्गाशरणरथ महोदयाः एव वैदिकमङ्गलाचरणम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्।
कल्पेतां द्यावा पृथिवी कल्पन्तामोप ओषधयः कल्पन्तामग्नयः पृथङ्मज्येष्ठ्याय सव्रताः ये अग्नयः समनसोऽन्तराद्यावा पृथिवी इमे वार्षिका ऋतु अभिकल्पमाना ओमिव देवा अभिसंविशन्तु तया देवतो गिरसभध्रुवे सीदताम् इषश्चोरजश्चो शारदा ऋतु अग्नेरन्तस्तेषुषि कल्पेतान्द्यावा पृथिवी कल्पन्तामाप ओषधयः कल्पन्ता मग्नयः पृथङ्मज्येष्ठ्याय सव्रताः ये अग्नयः समनसोऽन्तराद्यावा पृथिवी इमे आयुर्मे पाहि प्राणं मे पाह्यपानं मे पाहि व्यानं मे पाहि चक्षुर्मे पाहि श्रोत्रं मे पाहि वाचं मे पिन्वमनो मे जनवात्मानं मे पाहि धन्यवाद आचार्य दुर्गा शरणरथ महोदय भवतां मुखारविन्दता वैदिकी सरस्वती समागता तया भारत्या वयं तावत् अवश्यं विघ्नरहितं कार्यं कर्तुं प्रभवामः। इदानीम् अहम् अनुरुन्धे अस्माकं गुरवः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः तेषां मुखारविन्दात् स्वागतवचनात्मकम् आशीर्वचनं वयं श्रोष्यामः। आचार्यः प्रमोदचन्द्र मिश्र महोदय। मुखमुखम्भोज वनः सवधर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः व्यासश्री परिवारस्य व्याख्यानमालायाः अध्यक्षा आचार्याः हरे कृष्ण सत्पथि महोदयाः उपस्थिताः सर्वे भारतवर्षस्य प्रसिद्धाः काव्यशास्त्रानुरागिणः विद्वांसः अस्माकं परम सौभाग्यं यत् व्यासश्री पक्षतः अपूर्वोऽयं कश्चित् कार्यक्रमः प्रतिरविवासरं विना व्यतिक्रमं विधीयते। अत्र ये अध्यक्षतां कुर्वन्ति ते अस्माकं सर्वेषां सुपरिचिताः, न केवलं सुपरिचिताः अपि विश्वस्य संस्कृत जगति येषां तावत् वर्तते महती ख्यातिः। अतः तेषाम् अहम् आदौ अध्यक्षवर्याणां सत्पथि महोदयानां स्वागतं सुस्वागतं व्याहरामि। संस्कृते रत्नरूपाणाम् अध्यक्षाणां समेधताम् सादरं स्वागतं कुर्वे श्री हरे कृष्ण धीमताम्। संस्कृते रत्नरूपाणाम् अस्माकं अध्यक्षाः वयम् अतीव सौभाग्यवन्तः यत् रत्नरूपाः इमे सन्ति संस्कृते। समग्र भारतवर्षस्य यत्र कुत्रापि यः कोऽपि वन्दनीयः महनीयः कार्यक्रमः भवतु तत्र इमे एव आदौ गच्छन्ति आहूताः सन्तः। यतः वयम् एवं भूतां रत्नरूपाणां परिचयं प्राप्नुमः। निकटे एव विश्व वैष्णव सम्मेलनं संघटितं यत्र भारतवर्षस्य महामहिम राष्ट्रपति महोदयाः उद्घाटनं तत्र उपस्थिताः आसन् तस्मिन् कार्यक्रमे। अतः एवं भूताः रत्नरूपाः इमे आचार्याः संस्कृतस्य महाधीमन्तः येषां समुपस्थितिं प्राप्य सर्वे तत्र समुल्लसिताः। यदेव भारतस्य गौरवम् अपि तस्मात् संस्कृतजगतः परमं सौभाग्यमेव। तादृशाः परमवाग्मिनः अस्माकं अत्र प्रचोदकाः सन्ति। व्यासश्री परिवारस्य अध्यक्षाः सन्ति, मुख्याः सन्ति। व्याख्यानं व्याहरामि।
संस्कृते रत्नरूपाणां मध्यक्षाणं सुमेधसाम् सादरं स्वागतं कुर्वे श्रीहरे कृष्णधीमताम्। जानन्ति भवन्तः संस्कृत साहित्यस्य विशेषतः काव्यवाङ्मयस्य काव्यशास्त्रस्य एवं एको बिन्दुः नास्ति यस्मिन् विषये अत्र आलोचना न भवति। इतः पूर्वम् अस्माभिः श्रुतं काव्यस्य स्वरूप भेद प्रभेदादीनां विचारक्रमेण अनेकानि आलोचनानि सञ्जातानि। व्याख्यानमालायाः 88तमं व्याख्यानमिदं, यत्र विचारः वर्तते अस्माकम् अद्य शब्दचित्रविमर्शः इति। काव्यस्य भेदविचारे शब्दचित्रस्य गणनं कथं भवति? शब्दचित्र वाच्यचित्रम् अव्यङ्गं तवरं श्रुतं यद्यपि अवरकाव्यत्वेन अस्य गणनं, तथापि शब्दचित्रस्य एवं भूताः भेदाः एवं भूतम् आकर्षणं वर्तते यदेव व्याख्यातुं न शक्यते। सामान्यतया अति सुदीर्घतमोऽयं विषयः, तथापि अस्य विषयस्य व्याख्यानं कर्तुम् अस्माभिः सह सन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य साहित्य विभाग मुख्यः श्रीमन्तः वसंत कुमार मिश्र शर्माण। तेव इमं विषयं सम्यक् प्रबोधयिष्यन्ति। तेषामहं स्वागतं सुस्वागतं व्याहरामि। श्री वसंत कुमाराणां मिश्राणां कर्मिणां सताम् स्वागतं स्वागतं कुर्वे शब्दचित्र विमर्शने। शब्दचित्रस्य विमर्शन कार्यक्रमे तेषां स्वागतं सुस्वागतं व्याहरामः। पुनश्च न केवलं एतत्, अपि तु वन्दनीयाः विद्वांसः अस्माकं देशस्य अत्र संयुक्ताः सन्ति। तेषामपि स्वागतं विधातव्यम्। उपस्थिता विज्ञवरा मनोज्ञा राजन्तु देशं प्रतिमण्डपेऽस्मिन् सुस्वागतं स्वागतमत्र तेषां विद्यावतं दीप्तिमतां समेधाम्। उपस्थिता विज्ञवरा मनोज्ञा राजन्तु देशं प्रतिमण्डपेऽस्मिन् अस्मिन् व्यासश्री यज्ञमण्डपे ज्ञानमण्डपे जे विराजन्ते तेषां सर्वेषां स्वागतं सुस्वागतं। ते स्वस्वक्षेत्रे दीप्तिमन्तः सन्ति, तथापि काव्यशास्त्रस्य वेद प्रभेदादि विचारक्रमे अंशग्रहणं कृत्वा अस्मान् प्रोत्साहयन्ति। अतः उपस्थिता विज्ञवरा मनोज्ञा राजन्ति देशं प्रतिमण्डपेऽस्मिन् सुस्वागतं स्वागतमत्र तेषां विद्यावतं दीप्तिमतां समेधाम्। परन्तु एवतः कार्यक्रमः कथं प्रचलति? महान्तविद्वांसः तेन सार्धं विवेचकाः गवेषकाः छात्राः सर्वे सम्मिलिताः सन्ति। यदि व्यासस्य स्यात् तदा कथम् एतत् सम्भवेत्? एतदर्थम् इदम् अनुष्ठानम् अस्माकं प्रति रविवासरम् यत् एव प्रमोदस्थानं भवति। तत्र कारणं किम्? कारणं भवति भगवतः जगन्नाथस्य कृपाप्रसादः। श्रीमज्जगन्नाथ कृपाप्रसादात् प्रत्यर्कघस्रं बुधमोदनार्थं। श्रीमज्जगन्नाथ कृपाप्रसादात् प्रति अर्कघस्रं नाम प्रति रविवासरं बुधानां मोदनार्थं व्याख्यानमालां कुरुते सदा जानम जाव्यासश्री व्याख्यानमालां कुरुते साराजतं नित्यतया प्रकामम्। एवं भूतम् अनुष्ठानं भगवतः जगन्नाथस्य कृपया चिरकालं प्रकल्पतां विराजतां। जन्माध्यमेन वयं संस्कृतवाण्या सेवया साकं समग्रस्य संस्कृतवाङ्मयस्य अद्यतन कालं यावत् यद्विवेचनीयम् अस्ति तत् सेचयितुं क्षमाः भवामः। अतः तादृशस्य अनुष्ठानस्य ये आयोजकाः, ये संयोजकाः, ये प्रवर्तकाः, ये दिग्दर्शकाः
सर्वे वंदनीयाः सन्ति। सर्वेभ्यो नमो नमः। जयतु भारतम, जयतु संस्कृतम्। धन्यवाद आचार्याः। प्रणाम पुरस्सरमेव धन्यवाद। पुष्पाञ्जलिं समर्पयामि भवतां चरणारविन्दे। इदानीं शैव कालः समागतः येषां मुखविन्दात् साक्षात् सरस्वती समागमिष्यति। कदाचित् शब्दचित्ररूपा, कदाचित् अर्थचित्ररूपा, कदाचित् तु ध्वनिकाव्यरूपा, कदाचित् ध्वनिचित्ररूपा। अतः अहम् अनुरुन्धे अस्माकं प्रियतमः आचार्यः गुरव आचार्य हरिकृष्णमहोदयः तेषां मुखारविन्दात् यत् वचनामृतम् आगच्छति तेन वचनामृतेन अस्मान् कृतार्थी कुर्वन्तु इति। आचार्यः हरिकृष्ण सत्पथि महोदय। आदाः सर्वेभ्यः नमो नमः। व्यासश्री परिवारस्य ये वरिष्ठाः, कनिष्ठाः, तरुणाः, प्रवीणाः, निपुणाः सदस्याः, विद्वांसः अत्र उपस्थिताः, तेभ्यः सर्वेभ्यः अभिवादनं निवेदयामि। व्यासमण्डपस्य परिकल्पनार्थं कृतम् इति भवद्भिः सूचना प्राप्ता। न केवलं भारतवर्षे अपितु भारतात् बहिः अपि समग्र विश्वे व्यासमण्डपस्य महती प्रसिद्धिर्विद्यते। प्रतिभानुवासरम् अस्माभिः शास्त्रम् आधारीकृत्य यद् व्याख्यानम् आयोज्यते तत् व्याख्यानप्रदानार्थं व्यासमण्डपं तत्र मण्डयन्ति बहवः विद्वांसः। प्रतिवारं प्रतिभानुवासरं प्रतिभाषणम् एकः एक एव विद्वान् आगच्छति। ते आगत्य अस्मान् प्रति ते प्रोत्साहनं न केवलं अस्माकं कृते ते स्वकीयम् अभिभाषणं प्रददति शास्त्रम् आधारीकृत्य। सम्प्रति 88तमं व्याख्यानम् अस्माभिः आयोज्यते। अद्य व्यासमण्डपं मण्डयितुं ये समायाताः ते भवन्ति अस्माकम् अत्यन्तं सहृदयाः सुहृदः वसन्तकुमार मिश्र महोदयाः। अहं चिन्तयामि निदाघ शैत्यकालान् वसन्तः सम्प्रति समायातः अस्माकं व्यासश्री मण्डपस्य कृते, व्यासश्री परिवारस्य कृते। और यदा वसन्तः आगच्छति तदा जयदेवस्य शब्द सरस कोवल कांत पदावली अस्माभिः स्मर्यते। ललित लवंग लता परिशीलन कोमल मलय समीरे मधुकर निकर करम्बित कोकिल कूजित कुंज कुटीरे इति सरस कोमल कांत पदावली वसंतेन सार्धमेव संयुक्ता इयं पदावली। अतः अद्य अस्माभिः जब विषयः निर्धारितः सः विषयः तादृशः एव विषयः सरस कोमल कांत पदावली युक्तं काव्यं शब्दचित्रम् इति उच्यते। अस्माभिः गुरुपादैः प्रोफेसर प्रमोद चंद्र मिश्र महोदयैः तत्पूर्वं सूचना प्रदत्ता। मम्मटेन त्वौगुतम् अवरं स्मृतम्। अवरं नाम तत्तु अस्माकं ध्वनिकाव्यापेक्षया वा गुणीभूतकाव्यापेक्षया इदं शब्दचित्रं भवतु वा वाच्यचित्रं भवतु कदाचित् अवरं नाम अधवं भवति। किन्तु अहं कदाचित् चिन्तयामि यदा वयं सुरस्या सरसकोमलकान्तपदावलिं मधुरया मधुबोधित माधवीं मधुसमृद्धि समेधित मेधया मधुकरांगनया मुहुरोन्मद ध्वनिभृता निवृताख्यरमुज्जगे इत्यादि नवपलास पलास वनं पुरस्फुट पराग परागत पंकजं वा तत्र भवतु यत् किमपि भवतु यदि यदा शब्दचित्रस्य श्रवणं वयं कुर्मः तदा अहं चिन्तयामि यत् एतत् अवरं न भवति, अधिकं वरम्, अधिकतया वरम्, अधिकतया श्रेष्ठं भवति। तत्तु एव अस्माकं भवन्तः जानन्ति।
अवर काव्यस्य यत् उदाहरणं तत् उदाहरणं किम् अस्ति बुद्धेश्वर सप्तचित्रस्य उदाहरणं किं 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 स्वच्छन्दो छलदच्छ कच्छ कुहरच्छातितराम्बुच्छटा मूर्धन मोहमहर्षि हर्षवीत नानानि कन्नायवः तर्हि दरिद्रद्रुम भवन्तः पश्यन्तु इदम् अवरम् अथवा अधिकं वरं भवति अधिकं श्रेष्ठं भवति कुतः शब्दः भवति अस्माकं संस्कृत वाङ्मये ब्रह्मस्वरूपः शब्दः यत्र लीलायमानः दृश्यते शब्दः यत्र लीलायते तत्र ब्रह्मतत्त्वमेव लीलायते इदमन्धतमः कृष्णं जायते भुवनत्रयं यदि शब्दाह्वयं ज्योतिः आसंसारं न दीप्यते शब्दाह्वयं ज्योतिः अतः शब्दचित्रे यत् ज्योतिः विद्यते शब्देषु यत् ज्योतिः तत् शब्दचित्रे एव ज्योतिः विद्यते शब्दः परं ब्रह्म स्वरूपः वैयाकरणैः शब्दः एव परं ब्रह्म इति तैः प्रतिपादितम् तत्र शब्दानां चयनं यथा स्वच्छन्दो चलदच्च भवतु मधुरया मधुबोधित भवतु अत्र कवयः किं कुर्वन्ति चयस पुवार् शब्दानां चयनं कुर्वन्ति यद्यपि चयनं कुर्वन्ति तथापि स्वतःस्फूर्ततया जयदेवस्य मनसि एव एते शब्दाः आगच्छन्ति अतः तद् विषये अद्य आलोचनं भवति अद्य तु यः विषयः भवति गुरुत्वपूर्णः विषयः अस्माकं सविधे यदा वयं शब्दचित्रसम्बलितकाव्यं पठामः तदा रसिकाः श्रोतारः उत्थिताः भवन्ति आनन्दिताः भवन्ति उल्लसिताः भवन्ति सोऽयम् आनन्दः सोऽयम् उल्लासः सोऽयम् उत्साहः एव काव्यस्य आत्मरूपेण परिगण्यते काव्यस्य प्रमुख अभिमुख्य रूपेण परिगण्यते आविकं भवति मया सर्वदा कथ्यते एस्थेटिक डिलाइट एकम् आनंद तत्व प्राप्तिः एव तत्र अतीव अतीव मुख्यम् एव तत्र आभिमुख्यं भवति अतः सद्यः पर निर्वृत्तये कान्ता संमिततया उपदेशदुजे सद्यः पर निर्वृत्तये काव्यामृत रसेनान्तः चमत्कार वितन्यते भवन्तः सर्वे रसिकाः चिन्तयन्तु अविराज राजेन्द्र मित्र महोदयाः यदा शब्द चित्र काव्यमेव अस्माकं पुरतः उपस्थापयन्ति व्यङ्ग्य काव्यं ये उपस्थापयन्ति तस्य काव्यस्य श्रवणानन्तरम् अस्माकम् आनन्दः भवति अथवा अविराज राजेन्द्र मित्रस्य मदयति कवितां वदयति एवं प्रेण यदा शब्द संभारम् आनीय स्वकीयां कवितां श्रावयन्ति ते तदा श्रोतॄणां मनसि यः आनन्दः भवति तादृशः आनन्दः कदाचित् व्यङ्ग्यकाव्य वा गुणीभूत व्यङ्ग्यकाव्ये वा ध्वनिकाव्यस्य श्रवणादनन्तरमपि न भवति परन्तु साम्प्रतिकयुगे रसिकाणां कृते साम्प्रतिकयुगे श्रोतॄणां कृते अहं चिन्तयामि सरसकोमलकान्तपदावलिं शृणु तदा जयदेव सरस्वती मधुरया मधुबोधित माधवी मधुकरांगनया मुहुरुन्मदध्वनिवृता निवृताक्षरमुच्यते एवं प्रकारेण अतः कथयामि वसन्तरासवर्णन प्रसंगे जयदेवेन जा पदावली व्यवहृता सा पदावली भवति सरसकोमलकान्तपदावली तां पदावलीम् आधारीकृत्य अद्य विवेचना क्रियते केन क्रियते सोऽयं कालः सदा रम्यः वसन्तः समुपागतः शैत्यानन्तरं हेमन्त ऋतोः अनन्तरमेव बुद्धेश्वरेण इयमेव जा नौका सम्प्रति प्रचलति तस्या नौकायाः कर्णधारः बुद्धेश्वरः भवति अस्माकं
प्रमोदचन्द्र महोदयाः अस्माकं मुख्यः मार्गदर्शकः भवति। वयं तु सर्वे अस्या नौकायाः यात्रिणः भवामः। वयं तु मध्ये मध्ये केवलं दिग्दर्शनं मार्गदर्शनम् एव कुर्मः, किन्तु सः नौकां स्वयमेव साहित्यसागरे चालयति इति महान् आनन्दः। सः अस्माकं सर्वेषाम् आशीर्वादार्हः आशीर्वादभाजनं भवति। अस्माकं सोमनाथः प्रति रविवासरं सोऽपि सञ्चालयति, तस्य कृते सहायतां करोति। सत्यनारायण आचार्य महोदयाः तेपि अस्माकं यद्यपि यात्रिणः ते भवन्ति, तथापि बुद्धेश्वरस्य कृते कर्णधारस्य कृते ते महतीं सहायतामपि कुर्वन्ति। एवं प्रकारेण सर्वे मिलित्वा एव अस्माकं व्यासश्री परिवारस्य इमां व्याख्यानमालां चालयन्ति इति महान् आनन्दः अस्माकं भवति। 88तमं 90तमं भविष्यति, 100तमं भविष्यति। मया इतः पूर्वमुक्तं शास्त्रचर्चा द्वारा आरोग्य प्राप्तिः इदमेव अस्माकं मुख्यम् आभिमुख्यं। तदेव भविष्यति। मयूरशतक द्वारा कुष्ठरोगात् मुक्तिर्सञ्जाता। तेनैव प्रकारेण विश्वं यदि करुणामुक्तं भविष्यति, मासद्वयानन्तरं वा मासत्रयानन्तरं, तर्हि तत्र प्रभावः अस्माकं व्यासश्री परिवारस्य अवश्यमेव स्यात्। अतः आगच्छन्तु सर्वे। अद्य यः शास्त्रीयं तत्त्वं विद्यते अस्माकं सविधे, तस्य अन्वेषणार्थं परिशीलनार्थं अध्ययनार्थं अनुसंधानार्थं जे वसंत कुमार मिश्र महोदयाः उपस्थिताः, श्री जगन्नाथ संस्कृत विश्वविद्यालय साहित्य विभाग अध्यक्षाः ते व्युत्पन्नाः विद्वांसः स्वकीयं मतं मत उपस्थापयिष्यन्ति। शास्त्रेषु वर्णितम् अपि शब्दचित्रविषये बहु वर्णितमस्ति। अतः भवतु, किन्तु मम एतदेव मतं भवति, जत्र सरसकुमलकान्तपदावली, जत्र स्वच्छन्दोच्छलदच्चकच्च कुहरच्चातेत्तराम्बुच्चटा मूर्छन मोहमहर्षि हर्षविहिता स्नानानि काह्नायवः। एवं प्रकारेण मन्दाकिनी प्रपहमादृश्यते। तत्र दर्शकानां भवतु वा तत्र श्रोतॄणां भवतु, रसिकाणां सहृदयानां मनः अधिकतया समुल्लसितं भवति, आनन्दितं भवति। अतः वरं नाम अस्तु अधिकतया वरम् अधिकतया श्रेष्ठम् इति अकारः तत्र सूचयति, आधिक्यं सूचयति इति कथने अहं चिन्तयामि काचित् त्रुटिः साम्प्रतिकयुगे नैव भविष्यति। तादृश अनुभवः अपि अस्माकं भवति। ये सर्वे स्थिताः तेभ्यः सर्वेभ्यः पुनरेकवारम् अहम् अभिनन्दनं निवेदयामि। तां कृते अभिवादनं, कनिष्ठानां कृते मम शुभकामना शुभाशीर्वादः। व्यासश्री परिवारेण सार्धं सर्वे संयुक्ताः भवन्तु। योगयुक्ताः योगः, संयुक्तः नाम योगः। अतः तस्मात् योगी भवार्जुन। जे संस्कृतं पठन्ति ते योगिनः भवन्तु। योगिनः तदा भविष्यति जे ते युक्ताः भविष्यन्ति। कदा ते युक्ताः भविष्यन्ति? न यदा व्यासश्री परिवारेण सह सम्बद्धाः तदा ते युक्ताः, शास्त्रेण सार्धं युक्ताः, न केवलं परमात्मना सार्धं युक्ताः, अपितु ज्येष्ठेन सार्धं योगः युक्तः। तेनैव प्रकारेण शास्त्रेण सार्धं ये युक्ताः भवन्ति तेपि योगिनः भवन्ति। व्यासश्री परिवारेण सार्धं ये युक्ताः भवन्ति तेपि योगिनः भवन्ति। अतः तस्मात् योगी भवार्जुन। अहम् आनन्दितः यत् शताधिकाः छात्राः अत्र योगदानं कृत्वा योगिनं भवन्ति। अस्माकं योगेश्वरः स्वयमेव साक्षात् प्रमोदचन्द्र मिश्र महोदयाः, ते तु योगेश्वर स्वरूपः अस्माकं मार्गदर्शनं कुर्वन्ति। बुद्धेव तु अर्थस्वरूपः धनुर्धरः पार्थः। जत्र योगेश्वरः पार्थ, जत्र योगेश्वरः कृष्ण, जत्र पार्थ धनुर्धरः, तत्र श्री विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। अहं जानामि केवलं व्यासप्रसादात् एतत् सर्वं सम्भवति, नो चेत्
एतत् न संभवेत्। एतदर्थं व्यास प्रसादात् श्रीकृष्णार्जुनयोः जः संवादः प्रचलति तत्र संवादे वसन्तस्य जोगदाभ्यः सर्वेभ्यः अभिनन्दनम् अभिवादनं स्वागतं सुस्वागतं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। प्रणामपुरस्सरमेवाचार्याणां हरिकृष्ण सत्पति महोदयानां धन्यवाद पुष्पाञ्जलिं समर्पयामि। येषां प्रसादात् सकलेषु जातः साहित्य शास्त्रस्य महान् विकासः तेषां गुरूणाम् अभिनन्दनाय एषार्पिते अक्षरपुष्पमाला। महामान्य आचार्य हरिकृष्ण सत्पति महोदयाः ते संखारविन्दात् सरस्वती भवति श्रुता एव। इदानीं कालः समागतः। वसन्तकाले वसन्त आचार्य वसन्त महोदयानां मुखारविन्दात् एव मधुभारतीं श्रुष्यामः शब्दचित्तमुदरिकृत्य। अहम् आचार्यान् अनुरुन्धे। आचार्याः इदानीं तु शब्दचित्तमुदरिकृत्य स्वकीयं व्याख्यानम् उपस्थापयन्तु। आचार्याः महोदयाः। प्रणामः। नीलाचल निवास नित्याय परभद्र सुभद्रां जगन्नाथायते नमः। जयति जगन्नाथः। मन्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः शतज्ञान दीप व्याख्यानमाला या प्रवर्तते। तस्याः व्याख्यानमालायाः अद्य 88तमं व्याख्यानम्। व्याख्यानेऽस्मिन् विषयः शब्दचित्र विमर्शः। यः काव्यशास्त्र शृंखलान्तर्गतोऽस्ति। अस्मिन् सारस्वत कर्मणि उपस्थितान् सुरभारती समुपासकान् सर्वान् प्रणमामि। मन्यः अस्मासु सन्ति अस्यैव शतज्ञानदीप व्याख्यानमालायाः सभापतयः अन्ताराष्ट्रीय स्तरे ख्यातिम् आपन्नाः उदाहृताः संस्कृत विद्वांस महाकवयः गुणगण विभूषिताः विद्यासु प्रशासन कर्मसु च पारंगताः असद्गुरुपादाः आचार्याः हरे कृष्ण शतपथि महोदयाः तान् वन्दे। अस्मासु सन्ति संस्कृत साहित्य पाथोनिधि मंदरायमाणाः अनारतं काव्यामृत प्रदातारः प्रख्याताः कवि प्रजापतयः आचार्यः प्रमोद चंद्र मिश्र महोदयाः। नेट चेक करंतु नले लीव कर मीटिंग उन्होंने सुबह होने कहीं के कुशलाः संयोजकाः शतज्ञानदीप व्याख्यानमालायाः एतस्य कार्यक्रमस्य आशु श्रीमत रघुनाथ दास अभिनमामि। तथैव धन्यवाद कार्ये दायित्वं सम्पादयतः संस्कृत साहित्ये कृतभूरि परिश्रमान् विदुषः नृसिंहनाथ गुरु महोदयान् नमस्करोमि। कार्यक्रमेऽस्मिन् योगदानं कृतवतां व्युत्पत्तिं मां गुरूणां विदुषां विदुषिणां च कृते प्रणामान् निवेद्य उपस्थितान् गवेषकान् छात्रान् छात्राश्च समभिनन्द्य आरभे मदीयं कर्म। मान्यः अद्य चर्चायाः विषयः शब्दचित्र विमर्शः। एषः
प्रसंगः काव्य भेद विषयान्तर्गतः तत्रापि अधम काव्य भेदान्तर्गतोऽस्ति तदत्र दिङ्मात्रं प्रस्तूयते। विद्वांसः जानन्ति भवन्तः सहितयोः मंजुलतर शब्दार्थयोः भावः साहित्यमिति व्युत्पत्ति लभ्यस्य अर्थवतः साहित्यस्य काव्यं काव्यशास्त्रं चेति रूपद्वयं विद्यते इति। तत्र काव्यं लक्ष्यग्रन्थश्चेत् काव्यशास्त्रं लक्षणग्रन्थः। काव्यशास्त्रज्ञानेन काव्यस्य निर्माणे काव्यस्थितानां तत्त्वानां स्वरूप दोष गुणालंकारादीनां अवधारणे शक्तिः उन्मिषति इति कृत्वा तत्शास्त्रं पठनीयम् अवश्यम्। किमिदं काव्यं नाम इत्यत्र कथ्यते काव्यं कवेः कर्म व्यापारो वा स च व्यापारः कीदृशः इति प्रश्ने उत्तरति मम्मट भट्टः काव्यं लोकोत्तर वर्णना निपुण कवि कर्म। अस्मिन् संदर्भे व्यक्ति विवेकस्य महिम भट्टस्य कथनं समधिकं स्पष्टं दृश्यते। तन्मतेन कवि व्यापारो हि विभावादि संयोजनात्मा रसाभिव्यक्त्यव्यभिचारी काव्यमुच्यते। कवि व्यापारश्च न सामान्येन किन्तु विभावादि घटना स्वभावः तदुक्तम् अनुभाव विभावानां वर्णना काव्यमुच्यते। एतेन इदमेव अवधेयं यत् काव्यं सर्वथा रसयुक्तं भवति यतः रसहेतुभूतानां विभावादीनां वर्णना एव काव्यम् उच्यते। इत्थं सति ज्ञाते कवि व्यापारे काव्ये तल्लक्षणं स्वरूपं किमिति जिज्ञासायां काव्यशास्त्रिणः आलंकारिकाः तत्तत्शास्त्रे स्वीय दृष्टिकोणानुरूपं काव्यलक्षणं प्रस्तुवन्ति। तत्र काव्यस्य मुख्यत्वेन जीवितत्वेन आत्मत्वेन वा केचन अलंकारान् अपरे वक्रोक्तिम् अन्ये रीतिं केपि ध्वनिं केचन औचित्यं कतिपयः रसं काव्यस्य स्वरूप निरूपण स्थाने समावेश्य काव्यलक्षणं निरूपयन्ति। एतेषु मम्मट भट्टस्य काव्यलक्षणं तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति सर्वोत्कृष्टम् अतिव्याप्त्यादि दोषरहितमिति अभियुक्तवचनं विदितमस्ति भवद्भिः विद्वद्भिः। आलंकारिकाणाम् इयं सरणी प्रायशः अस्ति यत् आदौ स्वीयं काव्यशास्त्रे काव्यलक्षणम् उक्त्वा ततः परं काव्यभेदान् निरूपयन्ति। काव्यलक्षणं यदि काव्य सामान्य लक्षणं कथ्यते तर्हि काव्यभेदः भवति काव्य विशेष लक्षणम् इति। तदुक्तं काव्य प्रकाशस्य प्रसिद्ध टीकाकारेण झलकी अरूप नाम्ना ख्यातेन भट्ट वामाचार्येण काव्य सामान्ये लक्ष्यणे ज्ञाते विशेष जिज्ञासायाः उदयात् काव्य भेदान् आह इति। काव्य भेदः तावत् सामान्येन अत्र उपस्थाप्यन्ते ततः परं चित्र काव्यं प्रति गमिष्यामः। यथा काव्य सामान्य लक्षण प्रसंगे आलंकारिकाणां नाना मतं दृश्यते तथा काव्य विशेष लक्षण प्रसंगे नाम काव्य भेद प्रसंगे अपि नाना मतिः अक्षिलक्षी भवति। तत्र तावत् आलंकारिकाणां केषाञ्चन भेद विषयिणी चर्चा परिशील्यते चेत्
तर्हि द्विविधः मार्गः द्रष्टुं शक्यते। एकस्तावत् ध्वनि सिद्धान्तस्य प्रतिष्ठापनात् प्राक् नाम आनन्दवर्धनात् प्राक् काव्यभेद विचारः। प्राक् ध्वनिकालीनं काव्य विभाजनं सामान्यतः काव्यस्य बाह्यावस्थामादाय प्रावर्तत। तत्र भामह दण्डी वामनादिभिः आलङ्कारिकैः भाषा शैली छन्दः गद्यादिः बहिरङ्गावस्थाः गृहीत्वा काव्यस्य श्रेणी विभागः कृतो उच्यते। तत्र भामहस्य काव्य विभाजनं समधिकं स्पष्टं चास्ति, अधिकम् अपि अस्ति। असौ छन्दसः आधारेण काव्यं द्विविधं गद्यं पद्यं चेति, भाषायाः आधारेण काव्यं त्रिविधं संस्कृतं प्राकृतम् अपभ्रंशश्चेति, विषय दृष्ट्या काव्यं चतुर्विधं देवादिचरितसंसि कल्पित वस्तु कलाश्रितं शास्त्राश्रितं च, तथैव काव्यस्य प्रकार दृष्ट्या काव्यं पंचविधं महाकाव्यं नाटकम् आख्यायिका कथा अनिबद्धं नाम मुक्तकं काव्यम्। भाम तदा तथा दण्डी काव्यादर्शे काव्यं गद्यं पद्यं मिश्रम् इति रूपेण त्रिधा मनुते। वामनाचार्यः काव्यं गद्यं पद्यं चेति द्विधा इति वदति। एवं ध्वनितत्व स्थापनात् पूर्वं काव्य विभाजनं तत्र आलोचितम्। गच्छता कालेन यदा आनन्दवर्धनः समागतः ध्वनितत्वं च प्रतिष्ठापितवान्, ततः आरभ्य काव्य विभागः भिन्नतया विलोकितः। तदा प्रायः व्यञ्जनायाः प्राधान्यरूपं काव्य विभाजनं सर्वैः कृतं दृश्यते। स्वयं आनन्दवर्धनः काव्यं त्रिधा इति स्वीकरोति। तदुक्तं गुण प्रधान भावाभ्यां व्यङ्ग्यस्यैवं व्यवस्थिते काव्ये उभे ततोऽन्यः यत् तच्चित्रम् अभिधीयते। आनन्दवर्धनम् अनुसृत्य ममटाचार्यः काव्य प्रकाशे, रुयकाचार्यः अलङ्कार सर्वस्वे, पुनश्च अप्पय दीक्षितः चित्रमीमांसायां काव्यं त्रिधा ध्वनि गुणीभूत व्यङ्ग्य चित्कृत्य स्वोदाहरणं व्याख्यातवन्तः। अवश्यम् अप्पय दीक्षितेन चित्रं काव्यं तथा न व्याख्यातम् अनादरात्। विशिष्य शब्दचित्रं निरसमिति कृत्वा तदुपरि व्याख्यानं तेन न कृतम्। कालक्रमेण साहित्य दर्पणकारः समागतः। असौ ध्वनि गुणीभूत व्यङ्ग्याभ्यां काव्यं द्विविधमिति प्रत्यपादि अनेन विश्वनाथेन। ततः परम् आगतः पंडितराज जगन्नाथः, यः खलु सर्वतन्त्र स्वतन्त्रः। एषः उत्तमस्य मध्यमस्य अधमस्य इति रूपेण काव्यं चतुर्धा अस्ति इति अनेन स्वीकृतं, तदनुसारं प्रमाणितं च। गच्छता कालेन उत्कलीयः अलङ्कारिकः अन्य कश्चन अस्ति, जानन्ति विद्वांसः। असौ सप्तदश शताब्द्यः रघुनाथदासः। सः स्वकृतौ साहित्यभूषणे उत्तमं मध्यमं न्यूनम्, अत्र न्यूनम् इति पदम् अनेन प्रदत्तम्, अधमम् इति अवरम्भ। न्यूनं तत् त्रिधा परिकीर्तितम् इति उक्त्वा अधमस्थाने न्यूनमिति पदं व्यवहृत्य नावीन्यं किञ्चित् आनयति। तथैव बालानां सुखबोधाय विद्यते श्री कांतिचंद्र भट्टाचार्य संकलिता काव्यदीपिका इति काव्यशास्त्र संबलितो ग्रन्थः। तत्रासौ तृतीय शिखायां काव्यं ध्वनि गुणीभूत व्यङ्ग्यं चित्रमिति त्रिधा इति उक्त्वा आनन्दवर्धनादीन् समर्थयति। किंच काव्य विभाजन प्रसंगे दृश्यं श्रव्यं च तद्विधा इति विभागः अपि दृश्यते। तत्तु इंद्रिय ग्राह्य दृष्ट्या अयं विभागः कृतोऽस्ति। इदं मतं भरत विश्वनाथ महिमभट्टादीनां भवति।
इत्थम् अत्र त्रयोदश आलंकारिकाणां काव्य विभाजनं मनाक् आलोचितम्। आलोचनातः सारांशोऽयम् उपलब्धः यत् ध्वनितत्त्वम् अजानतां भामहादीनां काव्यभेदः काव्यस्य स्थूलं बाह्यं वा रूपं प्रदर्शयति। आनन्दवर्धन मम्मटादीनां काव्यभेदः काव्यस्य आन्तरं पक्षं पश्यति। इदानीम् आलोचयामः चित्रकाव्यलक्षणम् अधमकाव्यलक्षणं वा। एतदुपरि के अलङ्कारिकाः किं किम् उक्तवन्तः, किं किं निरूपितवन्तः, प्रतिपादितवन्तः, तदुपरि किञ्चित् आलोचयामः। उपर्युक्तात् काव्य विभाजन परिशीलनात् ज्ञायते यत् ध्वनि प्रस्थापन पराचार्यात् आनन्दवर्धनात् चित्रकाव्य प्रसंगः समारब्धः। वस्तुतः चित्रकाव्यस्य आलोचना आनन्दवर्धनेन एव विहिता आदौ इति मन्मतिः। किमिदं चित्रकाव्यं नाम इति ज्ञानात् प्राक् ध्वनिकाव्यस्य गुणीभूत व्यङ्ग्यकाव्यस्य च सामान्यतः लक्षण ज्ञानम् अपेक्षते, अन्यथा चित्रकाव्य ज्ञानं स्पष्टं न स्यात्। तत्र आनन्दवर्धनादीनां ध्वनिकाव्य लक्षण प्रसंगे मतं समानम् अस्ति। तत्र मम्मटस्य लक्षणम् इदमुत्तमम् अतिशयिनी व्यङ्ग्ये वाच्यात् ध्वनिर्बुधैः कथित इति विषये भवन्तः जानन्त्येव। तथैव अत्तादृशी गुणीभूत व्यङ्ग्यं व्यङ्ग्ये तु मध्यमम् इति मध्यमकाव्यस्य गुणीभूत व्यङ्ग्यस्य लक्षणम्। इदानीं किमिदं चित्रकाव्यं नाम विमृश्यते। चित्र शब्दस्य व्यवहारः आनन्दवर्धनात् पूर्वम् अलङ्कार शास्त्रे भृशं परिलक्षितोऽस्ति, परन्तु न सः काव्य विभागार्थकः। तत्र काव्यालंकार सूत्र वृत्तौ वामनाचार्यः कथयति तद्धि चित्रं चित्रपटवत् विशेष साकल्यात् काव्यालंकार सूत्र वृत्तौ। अत्र व्यवहृतं चित्रपदम् आलेख्यार्थे व्यवहरति। चित्रं नाम आलेख्यम्, अर्थात् दृश्यकाव्यं दशरूपकं चित्रपटवत् चित्रं विद्यते विशेष गुणाधिक्यात् इति तदीय कथन सारः। अमरकोशे चित्रपदे नैके अर्थाः आगच्छन्ति। तत्र चित्रं नाम रंगात्मकं भवति। विभिन्नाः तत्र वर्णाः विभिन्नाः रंगाः, यथा चित्रं किर्मीर कल्मास सबलिताश्च कर्बूरे इति अमरकोशः। तत्रैव चित्रपदं विस्मयार्थकम् अपि भवति। विस्मयोद्भूतमाश्चर्यं चित्रम् अपि। पुनश्च तत्रैव चित्रोपचित्रिता न्यग्रोधि इत्यादिकं लिखितम् अस्ति अमरकोशे वनौषधि वर्गे। तत्र चित्रा इति पदम् अस्ति। चित्रा नाम माया। किन्तु नानार्थ वर्गे चित्रस्य यः अर्थः कोशकारेण तत्र विहितः सः अर्थः अस्माभिः ग्राह्यः। चित्रं नाम आलेख्याश्चर्ययोश्चित्रम् इति नानार्थ वर्गः। एवं अमरकोशे चित्रपदं नानार्थकं सदपि काव्ये तत्र नानार्थ वर्गे स्थितस्य चित्रपदस्य अर्थः गृह्यते। अर्थात चित्रकाव्यम् इत्यत्र स्थितं चित्रम् इति पदम् आलेख्यार्थकम् आश्चर्यार्थकं द्योतयति। एतदपि ध्वन्यालोके आनन्दवर्धनेन साक्षात् वृत्तौ उक्तमस्ति। चित्रकाव्यं निरूपयता तेन कथितमस्ति चित्रं शब्दार्थभेदेन द्विविधं च व्यवस्थितम्
तत्र किंचित शब्द चित्रम वाच्य चित्रम अतः परम वृत्तौ एषः परिष्करोति व्यंग्यार्थस्य प्राधान्ये ध्वनि संगीत काव्य प्रकारः गुणीभूत व्यंग्यता ततः अन्यत् नाम रस भावादि तात्पर्य रहितम व्यंग्यार्थ विशेष प्रकाशन शक्ति शून्यम च काव्यम केवलम वाच्य वाचक वैचित्र्य मात्राश्रयेण उपनिबद्धम आलेख्य प्रख्यम अत्रैव आलेख्यमिति पदम तेन व्यवहृतम आलेख्य प्रख्यम जद आभासते तत् चित्रम न तन मुख्यम काव्यम काव्यानुकारः हि असौ अत्र वृत्तौ चित्र काव्यम वाच्य वाचक वैचित्र्य मात्राश्रयम आलेख्य प्रख्यम काव्यानुकार इति विशेषण पदत्रयम आनंद वर्धनेन व्यवहृतम प्रयुक्तम अस्ति तदत्र किंचित आलोच्यते चित्र काव्यम वाच्य वैचित्र्येण भवति नाम उत्प्रेक्ष्याद्यर्थालंकार सौंदर्येण तथैव वाचक वैचित्र्य नाम जोकादि शब्दालंकार वैचित्र्येण रचितं भवति चित्रकाव्यम पुनः तत् चित्रकाव्यम आलेख्य प्रख्यम भवति किमेतत् आलेख्य प्रख्यम लोचनकारेण अभिनव गुप्त पादेन वस्तुतः परिष्क्रियते किमिदम आलेख्य प्रख्यमिति तेनोक्तम आलेख्य प्रख्यम इति रसादि जीव रहितम अर्थात रसादि जीव रहितम अर्थात यथा भित्यादिषु चित्रितम अस्वादि चित्रम प्राणशून्यम सत् अपि दर्शकेषु आश्चर्यं जनयति दर्शकाः तद्दृष्ट्वा आनन्दम् अनुभवन्ति तथैव रसात्मरहितं चित्रकाव्यमपि उत्प्रेक्ष्या जमकाद्यलङ्कारैः अलङ्कृतं सत् सहृदयेषु विस्मयं हर्षं च जनयति इति आनन्दवर्धनस्य कथनाभिप्रायः तथैव चित्रकाव्यम न मुख्यम काव्यम काव्यानुकारः इति कथनेन कः अभिप्रायः एतस्य परिष्करणं लोचनकारः करोति चित्रकाव्यम मुख्य प्रतिकृति रूपम काव्यानुकारः नाम मुख्य प्रतिकृति रूपम अस्य तार्जमित्थं वक्तुं शक्यते यत् चित्रकाव्यम न ध्वनिवत् न वा गुणीभूत व्यंग्यवत् रस भावाद्यात्मतत्त्वयुक्तं जीवत् काव्यम् अस्ति अपितु मुख्यतया अनुकरण रूपं काव्यमिदं यथा आत्मस्थितस्य प्राणवतः वा जीवस्य आलेख्यं क्रियते चेत् तर्हि प्राणहीनं तत् अनुकरण रूपं भवति तदपि सौंदर्यमयं भासते तथैव चित्रकाव्यम् चित्रकाव्य प्रसंगे सर्वादौ आनन्दवर्धनः एव विस्तृतं निरूपयति अत्रापि पूर्वपक्षः वर्तते उत्तरपक्षोऽपि अस्ति यदा चित्रकाव्यं रसभावादि तात्पर्य रहितं व्यंग्यार्थ विशेष प्रकाशन शक्ति शून्यम् इति आनन्दवर्धनः कथयति तदा पूर्वपक्षः पृच्छति किमिदं चित्रं नाम यत्र न प्रतीयमानार्थ संस्पर्शः परन्तु काव्ये तथाविधः विषयः न विद्यते यत्र प्रतीयमानार्थः न स्यात् रसं विना काव्यं कथं स्यात् भो इति पृच्छन्ति पूर्वपक्षाः प्रतीयमानो हि अर्थः त्रिविधः वस्तु अलंकार रसादि भेदन त्रिविधः कदाचित् कवेः वर्णनायां वस्तुध्वनिः न भवेत् न वा अलंकार ध्वनिः किन्तु रसध्वनिस्तु अवश्यं विद्यते रसादीनाम् अभिषयत्वं काव्यस्य प्रकाश सम्भवति एव यत् जगत्
सर्वमेव वस्तु अवश्यम विभावत्वेन कस्यचित् रसस्य भावस्य वा अंगत्वं प्राप्ति। अस्य तात्पर्यमिदं यत् कविः काव्ये येषां नायक नायिका पर्वत नदी वनादीनां वर्णनां करोति तत् सर्वं विभावत्वेन वर्णयति। अर्थात ते नद्यादि प्रसंगः कदाचित् आलम्बन विभावत्वेन कदाचित् वा उद्दीपन विभाव रूपेण वर्ण्यन्ते। अतः यस्मिन् कस्मिन्नपि काव्ये विभावस्तु वर्ण्यत एव। एतेन विभावादि मूलकत्वात् रसभावादीनां वर्णना काव्ये अस्ति एव। अपि च रसादयः चित्तवृत्ति विशेषाः। अर्थात् कवेः कमपि विषयं पठतः पाठकस्य चेतसि हृदये वा क्रिया प्रतिक्रिया भावना वा उत्पद्यते, अत्र तु सन्देहो नास्ति। अर्थात ते चित्तवृत्ति विशेषः रसादयः भवन्ति। यदि वर्णनम युद्धस्य तर्हि रौद्रस्य भावना चित्ते दृश्यते। यदि गंगादि नदी वर्णना तदा देवादि विषयारतिर्भावः मनसि आयाति। अतः रसं विना किमपि वस्तु यदा नास्ति तदा चित्रकाव्यं रसादि शून्यं कथं भवेदिति पूर्वपक्षस्य शंका। उत्तरति आनन्दवर्धनः वस्तुतः एतत् सर्वं सत्यं यत् पूर्वपक्षेण उक्तं सर्वं सत्यम् एष स्वीकरोति आनन्दवर्धनः। आनन्दवर्धनः वदति सत्यं न तादृक् काव्यप्रकारः अस्ति यत्र रसः नास्ति, एतत् अहं स्वीकरोमि। किन्तु आनन्दवर्धनः चित्रकाव्य प्रसंगे एवं भणति किन्तु यदा रस भावादि विवक्षा शून्यः विवक्षा शून्यः कविः शब्दालंकारम् अर्थालंकारं वा उपनिबध्नाति तदा तद विवक्षापेक्षया रसादि शून्यता अर्थस्य परिकल्प्यते। एतेन इदमेवं ज्ञायते यत् रसभावादीनां प्रतीतिः सर्वेषु काव्य प्रकारेषु संभवत्यपि यत्र विवक्षा नाम वक्तुः इच्छा तु तात्पर्यमिति कथ्यते तन्मुखेन सह काव्य प्रकारः वेदितव्यः। यत्र विवक्षा तन्मुखेन काव्य भेदः। अतः चित्रकाव्ये कवेः विवक्षा न रसभावादिषु अपितु अलंकार प्रयोगैः पाण्डित्यस्य उत्कर्ष प्रतिपादनम्। तत्र विद्यमानोऽपि रसादिः परिदुर्बलः भवति। अतः विषयः सह निरसत्वं जाति। तदर्थं चित्रकाव्य प्रसंगे तेन स्पष्टम् उक्तं रसभावादि विषय विवक्षा विरहे सति अलंकार निबंधो यः स चित्र विषयो मतः। रसादिषु विवक्षा स्यात् तात्पर्य स्यात् विवक्षा तु स्यात् तात्पर्यवती यदा तदा नास्त्येव तत्काव्ये ध्वनिर्यत्र न गोचरः। आनन्दवर्धनस्य चित्रकाव्य विषयिणी जा चर्चा उपरि कृता तदाधारेण यदि कोऽपि मां पृच्छेत् ध्वन्यालोककारः चित्रकाव्यं काव्य प्रकारेण सानन्दं सान्तरं स्वीकरोति अथवा बलात्। यदि कोऽपि मां पृच्छेत् मन्मतं तावत् बलात् इति। कथमिति चेत् पश्यन्तु भवन्तः आदौ सः प्रधान गुण भावाभ्यां व्यङ्ग्यस्यैवं व्यवस्थिते उभे काव्ये काव्यद्वयं स्वीकरोति स्पष्ट रूपेण इति स्वीकृत्य ततः अन्यत् तत् चित्रमिति अभिधत्ते। तथैव अग्रे गत्वा पुनः सः किं कथयति पश्यन्तु। एतच्च चित्रं कवीनां विशृंखल गिरां रसादि तात्पर्यम् अनपेक्ष्य एव काव्य प्रवृत्ति दर्शनात् अस्माभिः परिकल्पितम्। अत्र परिकल्पितम् इति पदं तेन व्यवहृतम्। अतः यथा तस्य इच्छा नासीत् सः फलात् एव उदाहरणं दृष्ट्वा चित्रकाव्यमपि एकं काव्यकारमिति स्वीकरोति। एतेन असौ बाध्यत्वेन चित्रकाव्यं स्वीकरोतु इति भारवी माघादीनां काव्येषु
शब्दार्थालंकाराणां तथाविध प्रयोग दर्शनात् एवं वदति परिकल्पितमिति पदात् अपि तथा प्रतीयते किंच तेनापि चित्रकाव्यस्य काव्यकार प्रसंगे स्वमतं दर्शयता उच्यते थमिकानाम् अभ्यासार्थिनां चित्रेण व्यवहारः चित्रकाव्य कवयः न प्रौढाः इति तदीयः आशयः अस्तु तावत् तत्र गच्छता कालेन मम्मटोपि आनन्दवर्धनं समर्थितवान् तदुक्तं शब्दचित्रं वाच्यचित्रम् अव्यङ्ग्यं त्वरं श्रुतम् अत्र चित्रमिति गुणालङ्कारयुक्तं चित्रपदात् गुणालङ्कारयोः ग्रहणम् अव्यङ्ग्यं नाम स्फुट प्रतीयमानार्थरहितम् अवरं नाम अधमम् इति ततः परं पंडितराज जगन्नाथः अपि रसगंगाधरे आनन्दवर्धनस्य मम्मटस्य चित्रकाव्य विषयिणीं चर्चां स्वीकुर्वन् वाच्यचित्रं नाम अर्थालंकार प्रधानं काव्यं मध्यम काव्यकूटौ शब्दचित्रं नाम शब्दालंकार प्रधानं काव्यम् अधमकूटौ गणयति साहित्यभूषणकारः रघुनाथ दासः चित्रकाव्यम् अधममिति न उक्त्वा न्यूनमिति कथयति इति मया पूर्वं सूचितम् यथा उत्तमं मध्यमं न्यूनं तत् त्रिधा परिकीर्तितम् अत्र न्यूनमिति पदं तेन किमर्थं प्रदत्तम् इति विचारयन्तु भवन्तः प्रायः तन्मतेन एवं भवति वाच्यार्थे व्यङ्ग्यार्थे वाच्यार्थात् अधिक चमत्कार ध्वनि उत्तमं काव्यं पुनश्च व्यङ्ग्ये वाच्यापेक्षा अनुत्तमे अनुत्तमे इति पदस्य व्यवहारः अस्ति गुणीभूत व्यङ्ग्य काव्यं मध्यमं वा स्वीक्रियते तद्वत् यत्र काव्ये वाच्यार्थात् व्यङ्ग्यार्थः न अधिकः चमत्कारः न वा अनुत्तमः अतएव पूर्वोक्त द्वयापेक्षया न्यूनः तत्र चित्रकाव्यम् स्वयं असौ उल्लिखति चित्रं गुणालंकारयुक्तम् अधमं नाम पूर्वोक्त द्वयापेक्षया नाम ध्वनि गुणीभूत व्यङ्ग्यापेक्षया न्यूनं न तु असत् काव्यम् अर्थात् चित्रकाव्ये व्यङ्ग्यः नास्ति इति न अपि तु न्यूनतया विद्यते सन् अपि व्यङ्ग्यः तत्र विवक्षा नास्ति इति कृत्वा आनन्दवर्धनस्य पक्षोऽपि अत्र दृश्यते रघुनाथदासस्य काव्यशास्त्रे इदानीं चित्रकाव्यस्य भेदाः वयं तु जानीमः चित्रकाव्यं द्विविधं शब्दचित्रं वाच्यचित्रम् इति चित्रकाव्यस्य आलोचना आनन्दवर्धनेन यतः आरब्धा तेन द्विविधः भेदः अपि स्वीकृतः चित्रं शब्दार्थ भेदेन द्विविधं च व्यवस्थितम् इति उक्त्वा शब्दचित्रम् अर्थचित्रं चेति द्विधा कृतं तेन तथैव काव्यप्रकाशे मम्मटेनापि शब्दचित्रं वाच्यचित्रमिति उक्त्वा चित्रकाव्यस्य द्वैविध्यम् उपन्यस्तम् पुनश्च रसगंगाधरकारोऽपि स्वतन्त्रतया तत्र वाच्यचमत्कारः शब्दचमत्कृतिश्च इत्थं कथयता द्वैविध्यं स्वीकृतं तेन चित्रकाव्यम् एवं इदानीं शब्दचित्रं वस्तुतः अस्माकं मध्ये विषयः किं शब्दचित्रं चित्रकाव्यं शब्दार्थचित्रत्वेन द्विधा इति उपरि प्रदर्शितं सम्प्रति शब्दचित्रस्य किं लक्षणम् इति विचार्यते ध्वन्यालोककारः शब्दचित्रस्य लक्षणं स्पष्टं किमपि न कथयति केवलं शब्दचित्रं यथा दुष्कर यमक आदि इति उक्त्वा शब्द प्रधानमेतत् इति निरूपयति अस्मिन् प्रसंगे मम्मटः अपि मौनम् आचरति केवलं चित्रं गुणालंकार युक्तम् इति वदन् शब्दचित्रं तावत् शब्दगुणयुक्तं शब्दालंकार युक्तं चेति परोक्षं निर्दिशति पंडितराज जगन्नाथ तो अस्मिन् संदर्भे स्पष्टं मतम् उपस्थापयति सः ब्रवीति तत्र वस्तुतः लक्षणं तेन स्पष्टम् अभिहितं यत्र अर्थ चमत्कृत्यु पुष्कृता शब्द चमत्कृतिः प्रधानं तदधमं चतुर्थम् इति इदानीम् एवं शब्दचित्रम् अर्थचित्रम् इति चित्रकाव्यं द्विविधं
शब्दचित्रस्य लक्षण प्रसंगे ये केवलं पंडितराजस्य मतम् अस्माभिः लभ्यते। वस्तुतः मम्मटः काव्यप्रकाशे अपि स्पष्टं कथयति अन्वय तत्र श्लेषालंकार निरूपण प्रस्तावे मम्मटेन उक्तमस्ति इह दोष गुणालंकाराणां शब्दार्थगतत्वेन जो विभागः सह अन्वय व्यतिरेकाभ्यामेव व्यवतिष्ठते। एतस्मात् एतदेव वक्तव्यं भवति यत् शब्दचित्रं शब्दालंकार प्रधानं चेत् तत्र अन्वय व्यतिरेक नियमः स्वीकरणीयः। अर्थात एतस्शब्दे विद्यमाने अर्थः इति अन्वयः, अविद्यमाने च न सह अर्थः इति व्यतिरेकः। प्रकारान्तरेण वक्तव्ये शब्द परिवृत्यसहत्वं शब्दालंकारः शब्दगुणः एवं अस्माभिः एतत् सर्वं लक्षणं ज्ञातं। शब्द परिवृत्यसहत्वं शब्दालंकार इति नियमं नीत्वा वयम् अग्रे उदाहरणं प्रति गमिष्यामः। शब्दचित्रस्य उदाहरणानि कानिचित् अत्र उपस्थाप्यन्ते। शब्दचित्रे नाम शब्दालंकारे यः चमत्कारः विद्यते सः अर्थालंकार चमत्कारेण पोषितः भवति इति तत्र जगन्नाथ प्रभृतयः उक्तवन्तः। शब्दचित्रे शब्द परिवर्तनं न सह अलंकारः सहते इत्यपि अस्माकम् आलोचनायाम् आसीत्। ध्वन्यालोके अस्य उदाहरणं न प्राप्यते। चित्रकाव्यस्य स्वरूपम् अस्ति, भेदौ द्वौ विद्यते, परन्तु उदाहरणं प्रत्यक्षतया न प्रदाय आनन्दवर्धनः किं करोति, वदति कवीनां विशृङ्खल गिराम् इति वदति। नाम तादृशा केचन कवयः सन्ति जे काव्ये शब्दालङ्कारस्य अर्थालङ्कारस्य वा उदाहरणं प्रस्तुवन्ति इति सः कथयति परोक्षरूपेण। एतत् आनन्दवर्धनमतं नीत्वा वयं किरातार्जुनीयस्य शिशुपालवधस्य कानिचन पद्यानि अत्र उदाहरणं। तत्र शिशुपालवधस्य चतुर्थ सर्गस्य कश्चन श्लोकः शब्दचित्रस्य उदाहरणं। छायां निजस्त्री चटुलालसानां मदेन किंचित् चटुलालसानां कुर्बाणमुत्पिञ्जल जात पत्रैर्विहंगमानां जलजात पत्रैः। अत्र श्रीकृष्ण मुखेन रैवतक पर्वत वर्णना। रैवतक पर्वतः जलजात पत्रैः नाम जलजैः कमलैः इव आतपत्रैः नाम छत्रैः हंसादिभ्यः पक्षिभ्यः छायां प्रददाति इति अर्थः। अत्र लक्ष्यलक्षण समन्वयः कथं भवेत्। अत्र श्लोकस्य अर्थं प्रति वस्तुतः श्रोतॄणां रुचिः नास्ति, यथा शब्द संघटनं प्रति अस्ति। श्लोकेस्मिन् यमक नामकः शब्दालङ्कारः। तत्र चटुलालसानां चटुल अलसानाम् इति तत्र यमकम्। प्रथमं पदं चटुषु नाम प्रियवचनेषु लालसानां हंसानाम् इति अर्थं सूचयति। द्वितीयं पदं यदा भवति तत् चटु लकार अत्र ग्रहणं भवति चटु इत्यत्र। चपलानां नाम चपलानां अलसानां तत्र लालसानाम् आसीत्, अत्र अलसानां नाम आलस्य परायणानां हंसानाम् इत्यर्थं प्रकाशयति। तथैव पिञ्जल जातपत्रैः जलजातपत्रैः इत्यत्र जातपत्रैः इत्यत्र यमकम्। चटुलालसानां जातपत्रैः इति पदद्वय परिवर्तनेन नत्र यमकम्। अतः शब्द परिवृत्यसहत्वं यमकालङ्कारः। अतः अत्र रैवतक पर्वत विषये श्रीकृष्णस्य उक्तिः तथा पाठकेषु चमत्कारितां न आनयति यथा यमकालङ्कारः चमत्करोति। अतः एतत् शब्दचित्रस्य उदाहरणम्। तथैव अत्रापि
तिर्यक जोनि विषयत्वा तत्र हंसादीनां कथा अस्ति रसाभास यद्यपि वर्तते सः अस्फुट मध्यम समासानां प्रयोगात् तत्र माधुर्य गुणः यः जमकालङ्कारस्य अनुगुणः यतो हि चित्रं नाम गुणालङ्कार सहितमिति उक्तमस्ति मम्मटेन। किरातार्जुनीयात् एकं पद्यं स्वीकुर्मः। स्यन्दनानो चतुरगाः नो चतुरगाः सुरे भा विपत्तयः। किरातार्जुनीयस्य 15 सर्गे जमकालङ्कारस्य प्रभूतानि उदाहरणानि वयं द्रष्टुं पारयामः। अत्र अर्जुनेनाजितान् संग्राम विमुखान् प्रमथगणान् प्रति सेनापतेः कार्तिकेयस्य मनोबल वर्धन पूर्णं वचनं वर्णितमस्ति। अत्र जमक नाम शब्दालङ्कारः तस्यैव चमत्कारिता। तत्रापि कीदृशं जमकम् इत्युक्ते समुद्र नामकं जमकं। जमकस्य नाना भेदाः सन्ति। समुद्र नामकं जमकम् अत्र इति वयं वक्तुं शक्नुमः यतो हि प्रथमपादस्य तृतीयपादे अत्र द्वितीयपादस्य च चतुर्थपादे अत्र आवृत्तिः भवति। तदर्थम् अत्र समुद्र नामकं जमकम्। एवम् अत्र जमकालङ्कारस्य चमत्कारिता तत्रैव अस्माभिः सर्वं श्रुतं यत् किरातार्जुनीये एकं पद्यमस्ति न इति वर्णप्रयोगेण न नुन नुन्नु नुनु नाना नाना नना ननु नुन्नु नुन्नु ननुन्नेनो नानेना नुन्न नुन्न नुत्। अत्रापि कार्तिकेयस्य प्रमथ गणान् प्रति उक्तिः वर्तते जमकालङ्कारस्य चमत्कारी। पुनः मम्मटस्य तत् प्रसिद्धम् उदाहरणं तु वयं जानीमहे स्वच्छन्दो छलदच्छकच्छ कुहर इति। तत्र किमस्ति गङ्गानद्याः महिमा वर्णितः अस्ति। अस्यार्थम् एकेन वाक्येन ब्रूमश्चेत् तर्हि मन्दाकिनी गंगा बह युष्माकं भक्तानां मन्दतां नाम अज्ञानं पापं वा अन्नाय नाम झटिति विद्यात् नाम अपनयतात्। कीदृशी सा मन्दाकिनी इत्यस्य तत्र विशेषण पदत्रयं वर्तते। तत् स्वच्छन्दो छलदच्छ कच्छ कुहर तत्र विशेषण पदत्रयम् अस्ति। तद्विषये अहं न तत्र उपस्थापयामि। अत्र कथं शब्दचित्रम्। अत्र पद्ये छकारस्य रेफ इत्यस्य मूर्धन्य सकारस्य हकारस्य नकारस्य दकारस्य च असकृत प्रयोगात् अनुप्रासः तत्रापि वृत्तप्रासः। तस्य अलङ्कारस्य छटा सौन्दर्यं वा अत्र चेतः चमत्करोति। अयम् अनुप्रासः शब्दालङ्कारः। अतः एतत् शब्दचित्रस्य उदाहरणम्। यद्यपि अत्र मन्दाकिनी विषयः रत्याख्यः भावः अस्ति तथा च गंगा तीर्थान्तरात् आधिक्य वर्णनात् व्यतिरेकालङ्कारश्च व्यङ्ग्यः अस्ति। तथापि अनुप्रासे कवेः विवक्षा कवेः तात्पर्यम् सः रत्याख्यः भावः व्यतिरेकालङ्कार ध्वनिः वा अत्र तिरोधीयते। अतः अव्यङ्ग्यम् इदं काव्यम्। गुण विषय विचार्य चेत् वक्तुं शक्यते। अत्र गंगा गर्भ द्योतनाय दीर्घ समासादेः ऊज गुणः प्रकाशते यश्च अनुप्रासस्य अनुगुणः अस्ति। एवं तत्रैव काव्य प्रकाशस्य षष्ठे उल्लासे अपि एकं पद्यं वर्तते। शब्दचित्रस्य प्रथमम् अरुण छायस्तावत् ततः कनक प्रभः। अत्र चंद्रोदय वर्णना अर्थे अस्माकं रुचिः न वर्तते। केवलं वर्णानाम् असकृत प्रयोगः यः अस्ति यस्य अनुप्रासः अलङ्कारः तत्र अस्माकं रुचिः तत्र एव चमत्कारिता। तथैव पंडितराजस्य जगन्नाथस्य रसगंगाधरे अस्ति प्रसिद्धः सः श्लोकः शब्दचित्रस्य मित्रात्रिपुत्रनेत्राय त्रयी सात्रव सत्रवे गोत्रारीर गोत्रजत्राय गोत्रात्रे ते नमो नमः। अत्र भक्तः कश्चित् भगवन्तं विष्णुं शिवं वा अत्र विष्णुपक्षेपि अर्थः अस्ति शिवपक्षेपि अर्थः वर्तते नमस्करोति कश्चन भक्तः। तस्मै गोत्रात्रे नाम गवां धेनूनां त्रात्रे
त्रात्रे नाम रक्षकाय विष्णवे नमः अथवा गोः नाम वृषस्य त्रात्रे नाम रक्षकाय शिवाय नमः इति अर्थः। किंभूताय विष्णवे किंभूताय वा शिवाय इत्यत्र तत्र विशेषण पदानि केवलं सन्ति। किन्तु अत्र कथं शब्दचित्रं पंडितराजः वदति अत्र अर्थ चमत्कृतिः शब्द चमत्कृतौ लीना नाम अर्थे चमत्कारः अस्ति। अत्र विष्णुः स्वभाववर्णना अस्ति नयनस्य, शिवस्य स्वभाववर्णना अस्ति नयनस्य, स्वभावोक्तिः कदाचित् भवेत् अर्थालङ्कारः, किन्तु चमत्कारिता तत्र न वर्तते। यदि वा वर्तते न्यूना अस्ति तत्र चमत्कारिता। अतः सः वदति अर्थ चमत्कृतिः अत्र यद्यपि अस्ति सा चमत्कृतिः शब्द चमत्कृतौ लीना अस्ति। एवं पुनः अन्तिमम् उदाहरणम् उपस्थापयामि। काव्यदीपिकायाम् अस्ति एकं शब्दचित्रस्य उदाहरणं। कूजत कुंज कुटीर कौशिक घटा घुत्कारवत् कीचक स्तम्भाडम्बर मूक मौकुलिकुलः क्रौञ्चावतोऽयं गिरिः एतस्मिन् प्रचलाकिनां प्रचलताम् उद्वेजिताः कूजितैः रुद्वेलन्ति पुराण चन्दन तरु स्कन्धे सुकुम्भीनसाः। पद्यमिदं भवभूति विरचितस्य उत्तररामचरितस्य द्वितीयाङ्कात् उद्धृतमस्ति। अत्र शम्भुक नामकः कश्चन वृषलः ग्रामं वदति, भो राम अयं पुरो दृश्यमानः पर्वतः क्रौञ्च नामकः अस्ति। अत्र पर्वतस्य वर्णना क्रौञ्चाभिधस्य पर्वतस्य, यत्र उल्लूकाः निवसन्ति, मयूराः अपि सन्ति, सर्पाः भीताः पलायन्ते, किन्तु अर्थे अत्र तथा चमत्कारिता नास्ति यथा शब्दे। अत्र ककारस्य घकारस्य लकारस्य चकारस्य असकृत् प्रयोगः तस्यैव शब्दचित्रस्य शब्दालङ्कारस्य अत्र प्राधान्यं, तस्यैव चमत्कारिता। एवं शेषे इदमेव स्पष्टं भवति यत् चित्राख्यम् अधमं काव्यम् अस्ति एव, यतः चारुता अस्मादपि काव्यात् प्राप्यते। सहृदयात्र प्रमाणम् उपरि प्रदर्शितेभ्यः शब्दचित्रस्य उदाहरणेभ्यः एतत् प्रमाणितमपि भवति। अतः शब्दचित्रं नाम चित्रकाव्यस्य यत् विभाजनम् आनन्दवर्धन मम्मटादिभिः कृतं तत् विभाजनं सार्थमेव इति व्याख्यानस्यास्य मे निष्कर्षः। मत्कृते अवसर प्रदातृभ्यः मां च श्रुतवद्भ्यः भवद्भ्यः सर्वेभ्यः कृतज्ञतां विनिवेद्य विरमामि। नमो नमः। जयतु संस्कृतं, जयतु व्यासश्री परिवारः। धन्यवादाः आचार्यः वसंत कुमार मिश्र महोदयः। भवद्भिः श्रुता एव वसंत कुमार मिश्र महोदयानां मधुरा वैखरी या तो शब्दचित्रस्य रहस्यं सम्यक्तया उद्घाट्य अस्माकं यत्र शङ्कास्थलं तत् शङ्कास्थलमपि परिष्करोति। वस्तुतः चित्रकाव्यस्य भेदद्वयं शब्दचित्रम् अर्थचित्रं च। तत्र चित्रपदेन गुणालङ्कारयुक्तमिति मम्मटाचार्यैः उक्तमेव, अन्येपि तथैव स्वीकुर्वन्ति। मुख्यतया तत्र स्थितेपि व्यङ्ग्ये किमर्थम् अधमं किमर्थं प्रकाव्यमिति तत्र तु व्यङ्ग्यतत्त्वम् आधारीकृत्य एव काव्यभेदः स्वीक्रियते ध्वनिसम्प्रदाये। अद्यापि यदि अर्थः तथा नास्ति तर्हि तस्य काव्यं न स्वीक्रियते। अतः अर्थस्य नाम व्यङ्ग्यार्थस्य प्रतीयमानार्थस्य आत्मत्वं यत्र स्वीक्रियते तत्र तथैव भवति। एतदर्थं तत्र अवरपदेन अधमपदेन न्यूनपदेन वा तत्र व्यङ्ग्यार्थस्य न्यूनता स्वीकृता। तस्य पाठकाः अपि न्यूनाः भवन्ति। किन्तु रमणीयता एव काव्यस्य आत्मतत्त्वम् इति पण्डितराजप्रमुखाः सर्वे उक्तवन्तः, सर्वे स्वीकुर्वन्ति। अतः तत्र रमणीयता कुत्र अस्ति नाम शब्दे अस्ति। एतदर्थं तत्र शब्दचित्रम् इति उच्यते। आचार्यैः सम्यक्तया एव न केवलं
ग्रंथस्थान श्लोकानानीय अत्र उपस्थापितवन्तः, किन्तु लक्ष्यस्थलं विपुलमस्ति यथा किरातार्जुनीयं, पुनश्च न प्रतापरुद्र यशोभूषणस्य अस्माकम् अन्यत्रापि साहित्यभूषणस्य काव्यदीपिकायां अस्माकं पुरस्तात् चित्रकाव्यस्य यत् लक्ष्यस्थलं वर्तते, पुनश्च चित्रकाव्यस्य का आवश्यकता, चित्रकाव्यं विना काव्यजगत् स्थास्यति न वा इति सर्वं सम्यक्तया एव अस्माकं पुरस्तात् उपस्थितम्। अतः ते आचार्याः धन्यवादार्हाः, तेषां कृते धन्यवादपुष्पाञ्जलिः।